नमस्कारः। सप्तमी कक्ष्यायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं प्रथमं पाठं पठामः। पाठस्य नाम अस्ति सुभाषितानि। अनुशिक्षणस्य अस्मिन् भागे पाठस्य सविवरणं वाचनम् अस्ति। सुभाषितम् इत्यत्र पदद्वयम् अस्ति, सुभाषितं च। सु इत्युक्ते सुन्दरम्, उत्तमं, शोभनम्। भाषितम् इत्युक्ते वचनं, विचारः। सुभाषितम् इत्युक्ते सुन्दरं वचनं, गुड सेयिंग इत्यर्थः। सुभाषितम् इति एकवचनम् अस्ति, सुभाषितानि इति बहुवचनम् अस्ति। अधुना पाठस्य वाचनं कुर्मः। अहं पठामि, भवन्तः सावधानं शृण्वन्तु। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं, मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। सत्येन धार्यते पृथ्वी, सत्येन तपते रविः, सत्येन वाति वायुश्च, सर्वं सत्ये प्रतिष्ठितम्। दाने तपसि शौर्ये च, विज्ञाने विनये नये, विस्मयो न हि कर्तव्यो बहुरत्ना वसुन्धरा। सद्भिरेव सहासीत, सद्भिः कुर्वीत संगतिम्, सद्भिर्विवादं मैत्रीं च, नासद्भिः किञ्चिदाचरेत्। धनधान्यप्रयोगेषु, विद्यायाः संग्रहेषु च, आहारे व्यवहारे च, त्यक्तलज्जः सुखी भवेत्। क्षमा वशीकृतिर्लोके, क्षमया किं न साध्यते। शान्ति खड्गः करे यस्य, किं करिष्यति दुर्जनः। इदानीं पाठस्य विवरणं कुर्मः। प्रथमं सुभाषितं पठामः। अस्यां भूमौ कानि कानि वस्तूनि सन्ति? अस्यां भूमौ पर्वतः, नदी, वृक्षः, प्रस्तरः इत्यादीनि बहूनि वस्तूनि सन्ति। तत्र कानि कानि बहुमूल्यानि वस्तूनि सन्ति जानन्ति वा? तत्र सुवर्णं, रजतं, स्फटिकः, गोमेदः, माणिक्यं, मौक्तिकं, वज्रम् इत्यादीनि बहुमूल्यानि वस्तूनि सन्ति। एतानि बहुमूल्यानि वस्तूनि सामान्यतया रत्नानि इति उच्यन्ते। अस्मिन् विषये सुभाषितं किं वदति इति पश्यामः। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं, मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। अस्मिन् सुभाषिते बहूनि पदानि सन्ति। अत्र कानि कानि पदानि सन्ति इति विभज्य पश्यामः। पृथिव्यां त्रीणि रत्नानि जलम् अन्नं सुभाषितं, मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। श्लोके पदानि इतस्ततः भवन्ति। श्लोकार्थः सरलः न भवति। श्लोकस्य अर्थज्ञानाय पदानां पुनः व्यवस्थापनं कुर्मः, तदा वाक्यं सरलं भवति। एवं पदानां क्रमशः व्यवस्थापनम् अन्वयः इति उच्यते। अस्य सुभाषितस्य अन्वयं पश्यामः। पृथिव्यां त्रीणि रत्नानि सन्ति, जलम्, अन्नं, सुभाषितम् इति। परन्तु मूढैः पाषाणखण्डेषु एव रत्नसंज्ञा विधीयते। प्रथमां पङ्क्तिं पश्यामः। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम्। पृथिवी इत्युक्ते भूमिः। पृथिवी इति ईकारान्तस्त्रीलिङ्ग शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति। पृथिव्याम्। पृथिव्याम् इत्युक्ते भूमौ। त्रीणि इति संख्यावाचक शब्दः नपुंसकलिङ्गे अस्ति, सर्वदा बहुवचने एव भवति। रत्नानि इत्युक्ते श्रेष्ठवस्तूनि। रत्न इति अकारान्त नपुंसकलिङ्ग शब्दस्य प्रथमा विभक्तेः बहुवचनरूपम् अस्ति, रत्नानि। अधुना सुभाषितस्य अर्थम् अवगच्छामः।
पृथिव्यां कति रत्नानि सन्ति? सुभाषितं वदति पृथिव्यां त्रीणि रत्नानि सन्ति। त्रीणि रत्नानि कानि सन्ति इति जानन्ति वा? त्रीणि रत्नानि सन्ति जलम्, अन्नं, सुभाषितं च। पृथिव्यां तु बहूनि रत्नानि सन्ति, तर्हि किमर्थं सुभाषितं वदति पृथिव्यां त्रीणि रत्नानि एव इति? स्फटिकः, गोमेदः, माणिक्यं, मौक्तिकं, हीरकम् इत्यादीनि रत्नानि न सन्ति वा? पश्यन्तु, स्फटिकः, गोमेदः, माणिक्यं, मौक्तिकं, हीरकम् इत्यादि विना अपि जीवनं शक्यम् अस्ति, परन्तु जलं विना जीवनम् अशक्यम्, भोजनेन विना जीवनम् अशक्यम्, उत्तमविचारं विना अपि अस्माकं जीवनम् अशक्यम् अस्ति। तस्मात् एतानि त्रीणि एव बहुमूल्यरत्नानि सन्ति। अधुना द्वितीयां पङ्क्तिं पश्यामः। मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते इति। मूढैः इत्युक्ते मूर्खैः। मूढ इति अकारान्त पुंलिंग शब्दस्य तृतीया विभक्तेः बहुवचनम् अस्ति मूढैः। रत्नसंज्ञा इत्युक्ते रत्नस्य नाम, नेम ऑफ जेम। पाषाणखण्डेषु इत्युक्ते शिलाखण्डेषु अथवा पत्थर के टुकड़ों में, इन द स्टोन पीसेस इत्यर्थः। पाषाणखण्ड इति अकारान्त पुंलिंग शब्दस्य सप्तमी विभक्तेः बहुवचन रूपम् अस्ति पाषाणखण्डेषु। अत्र क्रियापदम् अस्ति विधीयते इति। विधीयते इत्युक्ते किया या समझा जाता है, इज डन और गिवन। विधीयते इत्यत्र वि उपसर्गः अस्ति, धा धातुः अस्ति, लट् लकारे प्रथम पुरुषस्य एकवचनम्। एषः कर्मणि प्रयोगः अर्थात् पैसिव वॉइस अस्ति। किं विधीयते? रत्नसंज्ञा विधीयते। कैः रत्नसंज्ञा विधीयते? मूढैः रत्नसंज्ञा विधीयते। कुत्र रत्नसंज्ञा विधीयते? पाषाणखण्डेषु रत्नसंज्ञा विधीयते। अधुना तात्पर्यं पश्यन्तु। जलं, भोजनं, सुवचनानि च अस्माकं जीवने महत्वपूर्णानि सन्ति। यतोहि जलं विना जीवनम् अशक्यं, भोजनं विना शरीरस्य पोषणम् असाध्यम् अस्ति, तथा सुवचनानि विना नैतिक विकासः न सम्भवति। तस्मात् बुद्धिमन्तः जनाः जलम्, अन्नं, सुभाषितं च अमूल्यरत्नानि इति वदन्ति, किन्तु सामान्याः जनाः शिलाखण्डेषु रत्नानि पश्यन्ति। सम्प्रति आङ्ग्लभाषायाम् अर्थं पश्यामः। There are only 3 gems on the earth, namely water, meal, and good sayings. But the stone pieces are named as gems by fools. अधुना हिंदी भाषायाम अर्थं पश्यामः। पृथ्वी पर 3 ही रत्न हैं, जल, अन्न और सुभाषित, परंतु मूर्खों के द्वारा पत्थरों के टुकड़ों को ही रत्न की संज्ञा दी जाती है। अधुना द्वितीयं सुभाषितं पठामः। अस्माकं देशस्य ध्येयवाक्यं किम् अस्ति? अस्माकं भारतदेशस्य ध्येयवाक्यम् अस्ति सत्यमेव जयते इति। अस्य अर्थः अस्ति सत्यस्य एव जयः भवति इति। अस्मिन् सुभाषिते सत्यस्य महत्त्वं वर्णितम् अस्ति। पश्यामः। सत्येन धार्यते पृथ्वी, सत्येन तपते रविः, सत्येन वाति वायुश्च, सर्वं सत्ये प्रतिष्ठितम्। सुभाषितस्य पदविभागं पश्यामः। सत्येन धार्यते पृथ्वी, सत्येन तपते रविः, सत्येन वाति वायुः च, सर्वं सत्ये प्रतिष्ठितम्। इदानीं सुभाषितस्य अन्वयं पश्यामः। पृथ्वी सत्येन धार्यते, रविः सत्येन तपते, वायुः सत्येन वाति च, सर्वं सत्ये प्रतिष्ठितम् अस्ति। पश्यन्तु, अस्मिन् श्लोके 4 वाक्यानि सन्ति। पृथ्वी सत्येन धार्यते, रविः सत्येन तपते, वायुः सत्येन वाति,
सर्वं सत्ये प्रतिष्ठितम्। प्रथमं वाक्यं पश्यामः। पृथ्वी सत्येन धार्यते। पृथ्वी इत्युक्ते धरा, सत्येन इत्युक्ते सत्यस्य द्वारा, बाय द यूनिवर्सल ट्रुथ। सत्य इति अकारान्त नपुंसकलिंग शब्दस्य तृतीया विभक्तेः एकवचनम्। धार्यते इत्युक्ते धारणं क्रियते। धार्यते इति धृधातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति। अत्र कर्मणि प्रयोगः अस्ति। कथं पृथ्वी सत्येन धृता अस्ति? पृथिव्यां बहवः व्यवहाराः भवन्ति। सत्यस्य कारणेन व्यवहारः सुगमः भवति। यदि सत्यं नास्ति तर्हि पृथिव्याम् अनाचारः भवति, सर्वम् अव्यवस्थितं भवति। सत्येन एव पृथिव्याः स्वस्थितिः भवति। पृथिवी सर्वेषां रक्षणं पोषणं च करोति। तस्मात् अस्माकं ऋषयः वदन्ति यत् पृथ्वी सत्येन धृता अस्ति। द्वितीयं वाक्यं पश्यामः। रविः सत्येन तपते। रविः इत्युक्ते सूर्यः, द सन। रवि इति इकारान्त पुंलिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति। तपते इत्युक्ते तपता है, शाइन्स, हीट्स, बर्न्स। तपते इति तप धातोः लट् लकारे प्रथम पुरुषस्य एकवचनम् आत्मनेपदी रूपं च अस्ति। अधुना वाक्यार्थम् अवगच्छामः। कथं सूर्यः सत्येन तपते? सूर्यः नियत समये उदयं प्राप्नोति तथा नियत समये अस्तं गच्छति। सूर्यः सर्वदा औष्ण्यं ददाति, तापं ददाति। सः सर्वदा प्रकृतिनियमं पालयति। सः प्रकृतितत्त्वस्य उल्लङ्घनं न करोति। अतः उक्तं सूर्यः सत्येन तपते इति। तृतीयं वाक्यं पश्यामः। वायुः सत्येन वाति। वायुः इत्युक्ते एयर। वायुः इति उकारान्त पुंलिंग शब्दस्य प्रथमा विभक्तेः एकवचनरूपम् अस्ति। वाति इत्युक्ते प्रवहति, ब्लूस्। वाति इति वा धातोः लट् लकारे प्रथमपुरुषस्य एकवचनम् अस्ति। यथा सूर्यः प्रकृतिनियमं पालयति एवं वायुः अपि प्रकृतिनियमं पालयति। मनीषिणः वदन्ति वायुः सत्यस्य कारणाद् एव प्रवहति। चतुर्थं वाक्यं पश्यामः। सर्वं सत्ये प्रतिष्ठितम्। शब्दार्थान् अवगच्छन्तु। सर्वम् इत्युक्ते सकलम्, एव्रीथिंग। सर्वम् इति सर्वनाम नपुंसकलिंग पदम् अस्ति। सत्ये इत्युक्ते इन द ट्रुथ। सत्य इति अकारान्त नपुंसकलिंग शब्दस्य सप्तमी विभक्तेः एकवचनरूपम् अस्ति। सत्ये इति। प्रतिष्ठितम् इत्युक्ते सुस्थितम् अथवा सम्यक् प्रकारेण स्थितम्, सिचुएटेड इत्यर्थः। अर्थात् एवं प्रकृतेः सर्वाः शक्तयः स्वनियमं पालयन्ति। तत्र सत्यम् एव एकं विशिष्टं तत्त्वम् अस्ति। सत्यं विना न किमपि प्रचलति। अधुना श्लोकस्य तात्पर्यम् अवगच्छामः। अस्मिन् श्लोके सत्यस्य महत्त्वं निरूपितम् अस्ति। इयं भूमिः सत्येन धृता अस्ति। सूर्यः सत्येन एव तपते। वायुः अपि सत्यस्य आधारेण एव सञ्चरति। जगति विद्यमानं सर्वं सत्ये प्रतिष्ठितम् अस्ति। सत्यमेव सर्वेषाम् आधारमूलं शक्तिमूलं च भवति। अतः अस्माभिः सर्वदा सत्यस्य पालनं करणीयम्। अधुना आङ्ग्लार्थं पश्यामः। द अर्थ इज सस्टेन्ड बाय द ट्रुथ। ट्रुथ मेक्स सन टू वार्म, हीट। एयर ब्लोज बाय द ट्रुथ एंड इन दिस वर्ल्ड एवरीथिंग इज सिचुएटेड इन द ट्रुथ ओनली। सत्य के द्वारा पृथ्वी को धारण किया जाता है। सत्य के कारण से ही सूर्य तपता है। सत्य के कारण से ही वायु बहती है और सब कुछ सत्य में ही प्रतिष्ठित है। अधुना तृतीयं सुभाषितं पठामः। जनाः कुत्र कुत्र अहंकारं प्रदर्शयन्ति इति भवन्तः जानन्ति वा? धनेषु, विद्यायां,
सौन्दर्ये इत्यादिषु स्थानेषु जनाः अहङ्कारं प्रदर्शयन्ति। अस्मिन् विषये सुभाषितं किं वदति पश्यामः। दाने तपसि शौर्ये च विज्ञाने विनये नये विस्मयो न हि कर्तव्यो बहुरत्ना वसुन्धरा। प्रथमं पदविभागं पश्यामः। दाने तपसि शौर्ये च विज्ञाने विनये नये विस्मयः न हि कर्तव्यः बहुरत्ना वसुन्धरा। अधुना अन्वयं कुर्मः। दाने तपसि शौर्ये विज्ञाने विनये नये च विस्मयः न हि कर्तव्यः यतो हि वसुन्धरा बहुरत्ना अस्ति। अधुना सुभाषिते आगतानां केषाञ्चन शब्दानाम् अर्थम् अवगच्छामः। दाने इत्युक्ते दानकार्येषु, तपसि इत्युक्ते तपस्यायां, शौर्ये इत्युक्ते पराक्रमे, विज्ञाने इत्युक्ते विशिष्टज्ञाने शास्त्रज्ञाने, विनये इत्युक्ते नम्रतायां, नये इत्युक्ते नीतौ, विस्मयः इत्युक्ते गर्वः अहङ्कारः, न हि कर्तव्यः इत्युक्ते न हि करणीयः, मस्ट नॉट बी डन। सम्प्रति वक्तुं शक्नुवन्ति वा कुत्र विस्मयः न हि कर्तव्यः? दाने तपसि शौर्ये विज्ञाने विनये नये च विस्मयः न हि कर्तव्यः। अत्र दान इति नपुंसकलिंग शब्दस्य सप्तमी विभक्तेः एकवचनरूपम् अस्ति दाने इति। तपस् इति नपुंसकलिंग शब्दस्य सप्तमी विभक्तेः एकवचनरूपम् अस्ति तपसि इति। शौर्य इति नपुंसकलिंग शब्दस्य सप्तमी विभक्तेः एकवचनरूपम् अस्ति शौर्ये इति। विज्ञान इति नपुंसकलिंग शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति विज्ञाने इति। विनय इति पुंलिंग शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति विनये इति। नय इति पुंलिंग शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति नये इति। किमर्थं विस्मयः न हि कर्तव्यः? वसुन्धरा बहुरत्ना अस्ति, अतः विस्मयः न हि कर्तव्यः। वसुन्धरा बहुरत्ना इत्युक्ते भूमिः बहुरत्नैः युक्ता अस्ति। अर्थात अस्माकं समाजे बहवः जनाः दानवीराः, शूरवीराः, धैर्यशालिनः, तपस्विनः, विज्ञानिनः, नीतिज्ञाः, विनयशीलाः च सन्ति। अतः एतादृशेषु विषयेषु अस्माभिः गर्वः न करणीयः। अधुना सुभाषितस्य तात्पर्यं पश्यामः। अहम् एव दानी अस्मि, अहम् एव तपस्वी अस्मि, अहम् एव शूरवीरः अस्मि, अहम् एव ज्ञानी अस्मि, एवं प्रकारेण अहङ्कारः न करणीयः। यतोहि एतादृशाः जनाः अस्मिन् लोके बहवः सन्ति। बहवः एतान् गुणान् धारयन्ति, न तु एकः एव। तस्माद् उक्तं वसुन्धरा बहुरत्नैः युक्ता अस्ति। सम्प्रति आङ्ग्लार्थं पश्यामः। One should not feel pride in his charity, austerity, valor, knowledge, modesty and morality, because the world is full of gems. हिन्द्यर्थः एवं अस्ति, किसी को भी अपने द्वारा दिए गए दान में, तपस्या में, वीरता में, शास्त्र ज्ञान में, नम्रता में और नीति में अहंकार नहीं करना चाहिए, क्योंकि ऐसे गुणों को धारण करने वाले इस संसार में बहुत हैं, सिर्फ कोई एक ही नहीं। इसलिए कहा गया है कि यह धरा अनेक रत्नों से युक्त है। अधुना चतुर्थं सुभाषितं पठामः। वयं जीवने बहुभिः जनैः सह वसामः, कीदृशजनैः सह व्यवहारः कर्तव्यः इति एतत् सुभाषितं वदति। सद्भिरेव सहासीत, सद्भिः कुर्वीत संगतिं, सद्भिर्विवादं मैत्रीं च नासद्भिः किंचिदाचरेत्। सुभाषितस्य पदविभागं कुर्मः। सद्भिः एव सः आसीत, सद्भिः कुर्वीत संगतिं, सद्भिः विवादं मैत्रीं च न असद्भिः किंचित् आचरेत्। सुभाषितस्य अन्वयं कुर्मः। सद्भिः सह एव
आसीता। सद्भिः सह संगतिं कुर्वीता। सद्भिः सह विवादं मैत्रीं च कुर्वीता। न असद्भिः सह किंचित् आचरेत्। अस्मिन् सुभाषिते चत्वारि वाक्यानि सन्ति। सद्भिः सह एव आसीता, सद्भिः संगतिं कुर्वीता, सद्भिः विवादं मैत्रीं च कुर्वीता, न असद्भिः किंचित् आचरेत्। प्रथमं वाक्यम् अवगच्छामः। सद्भिः सह एव आसीता। सद्भिः इत्युक्ते सज्जनैः, उत्तमैः, विद नोबल पीपल। सत् इति तकारान्त पुंलिंग शब्दः अस्ति। अस्य तृतीया विभक्तेः बहुवचनम् अस्ति सद्भिः इति। एव इत्युक्ते केवलम्। आसीत इत्युक्ते उपविशेत्। आसीत् इति आत्मनेपदीरूपम् अस्ति। आस् धातोः विधिलिङ् लकारे प्रथमपुरुषस्य एकवचनम् अस्ति। कैः सह एव आसीता, सद्भिः सह एव आसीता, अर्थात् सज्जनैः सह एव उपविशेत्। अग्रे पश्यन्तु। द्वितीयं वाक्यम् अवगच्छामः। सद्भिः संगतिं कुर्वीता। संगतिः इत्युक्ते वासः, सहगतिः, एसोसिएशन। संगतिम् इति इकारान्त स्त्रीलिङ्ग शब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति। कुर्वीता इत्युक्ते कुर्यात्, करणीयम्, मस्ट डू। कुर्वीता इति आत्मनेपदीरूपम् अस्ति। क्रीधातोः विधिलिङ् लकारे प्रथमपुरुषस्य एकवचनम् अस्ति। वाक्यार्थः अस्ति सज्जनैः सह सम्मिल्य गमनागमनं करणीयम्। तृतीयं वाक्यं पठामः। सद्भिः विवादं मैत्रीं च कुर्वीता। विवादः इत्युक्ते वादः, चर्चा, डिस्कशन। विवाद इति अकारान्त पुंलिंग शब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति विवादम्। मैत्रीम् इत्युक्ते मित्रतां, सख्यम्, एमिटी, फ्रेंडशिप। मैत्री इति ईकारान्त स्त्रीलिङ्ग शब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति मैत्रीम्। वाक्यार्थः अस्ति सज्जनैः सह एव चर्चा, मित्रता वा करणीया। किमर्थम्? सज्जनैः सह सम्भाषणेन, वादेन, चर्चया च अस्माकं विचारस्य वृद्धिः भवति। न असद्भिः किंचित् आचरेत्। कैः सह किंचित् अपि न आचरेत्। असद्भिः सह न किंचित् आचरेत्। असद्भिः अर्थात् दुर्जनैः सह, विद विक्ट पीपल। असत् इति तकारान्त पुंलिंग शब्दस्य तृतीया विभक्तेः बहुवचनम् अस्ति असद्भिः। न किंचित् इत्युक्ते किमपि अथवा नथिंग। आचरेत् इत्युक्ते व्यवहरेत्, मस्ट बिहेव। आचरेत् इति आ उपसर्गपूर्वकस्य चर धातोः विधिलिङ् लकारे प्रथमपुरुषस्य एकवचनम्, अर्थात् दुर्जनैः सह किंचित् अपि न व्यवहरेत्। अधुना तात्पर्यं पश्यामः। साधुजनैः सज्जनैः सह सर्वदा भवितव्यम्। तेषां वचनं श्रुत्वा कार्यं दृष्ट्वा अस्माकं विकासः भवति। दुर्जनैः सह वासः कदापि मास्तु। दुर्जनान् दृष्ट्वा तेषां वचनं श्रुत्वा वयमपि अनुकरणं कुर्मः। तेन अस्माकम् अधोगतिः भवति। अतः दुर्जन संगतिः मास्तु, सर्वदा सज्जन संगतिः भवतु। संप्रति हिंदी अर्थम पश्यन्तु। इस संसार में सज्जनों के साथ ही बैठना चाहिए, उनके साथ ही संगति करनी चाहिए, सज्जनों के साथ ही वाद विवाद और मित्रता करनी चाहिए। दुर्जनों के साथ कुछ भी व्यवहार नहीं रखना चाहिए। आंग्लार्थम पश्यामः। One should sit with noble people, be with noble people, argue with noble people, and make friendship with noble people. Nothing should be done with wicked people. अधुना पंचमं सुभाषितं पठामः। धनधान्य प्रयोगेषु, विद्यायाः संग्रहेषु च, आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। संप्रति
पद विभागं पश्यामः। धनधान्य प्रयोगेषु विद्यायाः संग्रहेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। सुभाषितस्य अन्वयं पश्यामः। धनधान्य प्रयोगेषु विद्यायाः संग्रहेषु च त्यक्तलज्जः सुखी भवेत्। आहारे व्यवहारे च अपि त्यक्तलज्जः सुखी भवेत्। श्लोकानुसारं कः सुखी भवति? उत्तरम् अस्ति त्यक्तलज्जः सुखी भवति। त्यक्तलज्जः इत्युक्ते यः लज्जां त्यक्तवान्। लज्जा इत्युक्ते संकोचः, शाइनेस्। वयं कदाचित् लज्जाम् अनुभवामः, लज्जा अपेक्षते, किन्तु सर्वदा लज्जा न करणीया। कुत्र कुत्र न करणीया इति पश्यामः। धनप्रयोगे लज्जा न करणीया। धान्यस्य अथवा अन्नस्य संग्रहे लज्जा न करणीया। तृतीयं, विद्यार्जने लज्जा न भवेत्। चतुर्थं, भोजन समये संकोचः न करणीयः। अपि च अन्य दैनिक व्यवहारेषु अपि स्पष्टता निमित्तं लज्जा त्यक्तव्या। अधुना सुभाषितस्य एकैकं वाक्यम् अवगच्छामः। वाक्यम् अस्ति धनधान्य प्रयोगेषु त्यक्तलज्जः सुखी भवेत्। धनधान्य प्रयोगेषु इति शब्दस्य अर्थः अस्ति धनस्य धान्यस्य च उपयोगेषु। धनधान्य प्रयोग इति अकारान्त पुंलिंग शब्दस्य सप्तमी विभक्तेः बहुवचनम् अस्ति। धनधान्य प्रयोगेषु त्यक्तलज्जः इत्युक्ते संकोचरहितः, शाइलेस्। त्यक्तलज्जा इति अकारान्त पुंलिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति त्यक्तलज्जः। सुखी इत्युक्ते प्रसन्नः, सन्तुष्टः। सुखिन् इति नकारान्त पुंलिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति सुखी। भवेत् इत्युक्ते वर्तेत, मस्ट बी। भवेत् इति शब्दः भूधातोः विधिलिङ् लकारे प्रथमपुरुषस्य एकवचनम् अस्ति। वाक्यार्थम् अवगच्छामः। धनप्रयोगे लज्जा न करणीया। धनस्य दाने स्वीकरणे च गणना विषये सर्वदा स्पष्टता आवश्यकी। यथा आपणे कः करोति। धान्यस्य अन्यस्य संग्रहे उपयोगे वा लज्जा न करणीया। तत्र संकोचकरणेन हानिः भवितुम् अर्हति। द्वितीयं वाक्यं पठामः। विद्यायाः संग्रहेषु च त्यक्तलज्जः सुखी भवेत्। विद्यायाः इत्युक्ते शिक्षायाः, ज्ञानस्य। विद्या इति आकारान्त स्त्रीलिंग शब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति विद्यायाः। संग्रहेषु अर्थात् एकत्रीकरणेषु, इन एक्वायरिंग। संग्रह इति अकारान्त पुंलिंग शब्दस्य सप्तमी विभक्तेः बहुवचनम् अस्ति संग्रहेषु। पश्यन्तु, पठन समये अस्माकं संशयः भवति। तदा संकोचं विना शिक्षकाणाम् अथवा मित्राणां समीपे प्रश्नः करणीयः। यदि संकोचं कुर्मः तर्हि किं भवति? ज्ञानं प्राप्तुं न शक्नुमः खलु। अतः विद्याभ्यास समये लज्जा त्यक्तव्या एव। तृतीय वाक्यस्य अर्थम् अवगच्छामः। आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। आहारे इत्युक्ते भोजने। आहार इति अकारान्त पुंलिंग शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति। व्यवहारे इत्युक्ते आचरणे, इन बिहेवियर। व्यवहार इति पुंलिंग शब्दस्य सप्तमी विभक्तेः एकवचनं व्यवहारे। वाक्यार्थः अस्ति भोजन समये यत् आवश्यकं तत् प्रष्टव्यम्, यद् न आवश्यकं तत् मास्तु इति विना संकोचं वक्तव्यम्, अन्यथा कष्टं भवति। आहार पदार्थः व्यर्थः भवति। अन्यजनैः सह सामान्य व्यवहारे अपि यः संकोचरहितः भवति सः सुखम् आप्नोति। इदानीं तात्पर्यम् अवगच्छामः। धनस्य सम्पत्तेः उपयोगेषु, ज्ञानस्य संग्रहे, भोजन सन्दर्भे, अन्यैः जनैः सह आचरणे च एतेषु स्थानेषु यः संकोचरहितः अस्ति तस्य जीवनं सुगमं भवति। हिंदी अर्थः अस्ति धन धान्य के प्रयोग में और विद्या के संग्रह में तथा आहार व्यवहार में लज्जा को छोड़ने वाला ही सुखी होता है।
आंग्लार्थः those who don't feel shy in the way they use wealth and food, in knowledge, in acquiring food and in personal relations, will always be happy. अधुना षष्ठं सुभाषितं पठामः। क्षमा वशीकृतिर्लोके क्षमया किं न साध्यते, शान्ति खड्गः करे यस्य किं करिष्यति दुर्जनः। श्लोकस्य पदविभागं कुर्मः। क्षमा वशीकृतिः लोके क्षमया किं न साध्यते, शान्ति खड्गः करे यस्य किं करिष्यति दुर्जनः। सम्प्रति श्लोकस्य अन्वयं पश्यामः। लोके क्षमा वशीकृतिः अस्ति, क्षमया किं न साध्यते। यस्य करे शान्ति खड्गः अस्ति, तस्य दुर्जनः किं करिष्यति। श्लोकेऽस्मिन् वाक्यत्रयम् अस्ति। क्षमा वशीकृतिर्लोके क्षमया किं न साध्यते, शान्ति खड्गः करे यस्य किं करिष्यति दुर्जनः। अस्मिन् सुभाषिते क्षमायाः शान्तेः च महत्त्वं वर्णितमस्ति। अधुना एकैकं वाक्यम् अवगच्छामः। प्रथमं वाक्यम् अस्ति क्षमा वशीकृतिर्लोके। क्षमा इत्युक्ते सहनशीलता, फॉरगिवनेस। क्षमा इति आकारान्त स्त्रीलिंग शब्दः अस्ति। प्रथमा विभक्तिः एकवचनम् अस्ति। वशीकृतिर्लोके इत्यत्र शब्दद्वयम् अस्ति, वशीकृतिः लोके च। वशीकृतिः इत्युक्ते वशीकरणं, कैप्टिवेशन। वशीकृति इति स्त्रीलिंग शब्दः अस्ति। प्रथमा विभक्तेः एकवचनम् अस्ति, वशीकृतिः। लोके इत्युक्ते जगति। लोक इति अकारान्त पुंलिंग शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति, लोके। अर्थात् अस्मिन् जगति क्षमा सर्वान् वशीकरोति इत्यर्थः। अधुना द्वितीयं वाक्यम् अवगच्छामः। क्षमया किं न साध्यते इति कविः प्रश्नं करोति। अर्थात् क्षमया सर्वं साधयितुं शक्यते। क्षमा इत्युक्ते सहनशीलता, फॉरगिवनेस। क्षमा इति आकारान्त स्त्रीलिंग शब्दः अस्ति। अस्य तृतीया विभक्तेः एकवचनम् अस्ति, क्षमया इति। साध्यते इत्युक्ते साधयितुं शक्यते अथवा कैन बी अचीव्ड। साध इति धातोः लट्लकारे प्रथमपुरुषस्य एकवचनम् अस्ति। कर्मणि प्रयोगः च अस्ति, साध्यते इति। वाक्यार्थः अस्ति अस्मिन् संसारे क्षमा एका महती शक्तिः अस्ति। क्षमाम् उपयुज्य जनानां वशीकरणं शक्यम् अस्ति। सम्प्रति तृतीयं वाक्यं पश्यामः। शान्ति खड्गः करे यस्य किं करिष्यति दुर्जनः। शान्ति खड्गः इत्युक्ते शान्ति कृपाणः, कामनेस एज अ वीपन। शान्ति खड्ग इति अकारान्त पुंलिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, शान्ति खड्गः इति। करे इत्युक्ते हस्ते, इन हैंड। कर इति अकारान्त पुंलिंग शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति, करे इति। यस्य इत्युक्ते जिसका। करिष्यति इत्युक्ते करेगा, विल डू। करिष्यति इत्यत्र क्री धातोः लट्लकारे प्रथमपुरुषस्य एकवचनम् अस्ति। दुर्जनः अर्थात् दुष्टः जनः, विक्ड मैन। दुर्जन इति अकारान्त पुंलिंग शब्दः अस्ति। प्रथमा विभक्तेः एकवचनम् अस्ति, दुर्जनः इति। वाक्यार्थं पश्यामः। शान्तिः एकं तादृशं शस्त्रं भवति यः अतीव प्रभावशाली अस्ति। यस्य हस्ते शान्तिरूपी खड्गः भवति, दुर्जनः तस्य जनस्य कथमपि हानिं कर्तुं न शक्नोति। संस्कृतार्थं पश्यामः। क्षमा इति गुणेन सर्वेषां जनानां वशीकरणं कर्तुं शक्यते। यथा पूर्वम् अंगुलिमालः इति हन्ता बुद्धस्य पुरतः आगत्य तं भायितवान्, मारयितुम् अपि प्रयत्नं कृतवान्। तदापि बुद्धः शान्त्या स्थितवान्। बुद्धस्य तादृशेन व्यवहारेण सः हन्ता अपि क्रोधं परित्यज्य शान्तः भूत्वा सज्जनः जातः। अतः क्षमा अथवा शान्तिः इति एतत् एकं शस्त्रम् अस्ति।
तस्य तुलना खड्गेन सह कृता अस्ति, तस्य खड्गस्य पुरतः कोऽपि क्रुद्धः स्थातुं न शक्नोति। हिंद्यर्थम पश्यामः। संसार में क्षमा सबसे बड़ा वशीकरण है। उससे क्या नहीं प्राप्त किया जा सकता है। जिसके हाथ में शांति की तलवार हो, उसका दुष्ट क्या बिगाड़ सकता है, अर्थात कुछ नहीं बिगाड़ सकता। आंग्लार्थम पश्यामः। Forgiveness is the biggest captivating force in this world. One can attain everything through it. Even a wicked person cannot harm the one who holds the sword of peace in his hand. अस्मिन् पाठे वयं पठितवन्तः जलम्, अन्नं, सुभाषितम् इत्येतेषां महत्त्वं, सत्यपालनस्य आवश्यकता, कुत्रापि अहङ्कारः न करणीयः, कैः सह सङ्गः कर्तव्यः, स्पष्टव्यवहारस्य आवश्यकता, जीवने क्षमायाः महत्त्वम् इति। एतावता प्रथमपाठस्य सविवरणं वाचनं समाप्तम्। अभ्यासभागे पुनः मिलामः। धन्यवादाः।